सुचरितानि तानि त्वयोपास्यानि नो इतराणि एके चास्मच्छ्रेया गुंसो ब्राह्मणाः तेषां त्वयासनेन प्रश्वसितव्यम् श्रद्धया देयम् अश्रद्धया देयम् श्रिया देयम् भिया देयम् संविदा देयम् अत यदि ते कर्म विचिकित्सा वा वृत्त विचिकित्सा वा स्यात् एतत्र ब्राह्मणा आसम्मर्षिणः युक्ता आयुक्ताः अलोक्षा धर्मकामास्युः यथा ते तत्र वर्तेरन् तथा तत्र वर्तेताः अथाभ्या आख्यातेषु एतत्र ब्राह्मणा आसम्मर्षिणः युक्ता आयुक्ताः अलोक्षा धर्मकामास्युः यथा ते तेषु वर्तेरन् तथा तेषु वर्तेताः एष आदेशः एष उपदेशः एषा वेदोपनिषत् एतदनुशासनम् एवमुपासितव्यम् एवमुचैतदुपास्यम् शन्नो मित्रशं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिशम् ऋतमवादिशं सत्यमवादिशं तन्मामावीत् तद्वक्तारमावीत् आवीन्माम् आवीत् वक्तारम् ॐ शान्ति शान्ति शान्तिः। बालसुब्रह्मण्यम जी। नमस्ते जी। ओम सहना भवतु। ओम सहना भवतु। ओम सहना भवतु। सहनौ भुनक्तु। सहनौ भुनक्तु। सहनौ भुनक्तु। सह वीर्यं करवावहै। सह वीर्यं करवावहै। सह वीर्यं करवावहै। तेजस्विनावधीतमस्तु मा विद्विषावहै। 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 ओम शांति शांति शांतिः। ओम शांति शांति शांतिः। ओम शांति शांति शांतिः। ब्रह्मविदा आप्नोति परम्। ब्रह्मवेत्ता आप्नोति परम्। ब्रह्मवेत्ता आप्नोति परम्। ब्रह्मविदा आप्नोति परम्। ब्रह्मवेत्ता आप्नोति परम्। ब्रह्मवेत्ता आप्नोति परम्। ब्रह्मविदा वदिता अल्ल विदा ब्रह्मवेत्ता ब्रह्मविदा आप्नोति परम्। ब्रह्मवेत्ता वदिता इल्ल वदिता इल्ल ब्रह्मविदा ब्रह्मवेत्ता आप्नोति परम्।
ब्रह्मविदाप्नोति परम् तदेशाभ्युक्ता तशेषा युक्ता तशेषा युक्ता तद्देशाभ्युक्ता तशेषा युक्ता तशेषा युक्ता तद्देश शेषाल तद्देशाभ्युक्ता तदेषा युक्ता तदेषा युक्ता सत्यं ज्ञानमनन्तं ब्रह्म सत्यं ज्ञानमनन्दं ब्रह्म सत्यं ज्ञानमनन्दं ब्रह्म यो वेद निहितं गुहायाम् यो वेद निहितं गुहायां यो वेद निहितं गुहायां परमे व्योमन् परमे व्योमन् यो वेद निहितं गुहायां परमे व्योमन् यो वेद निहितं गुहायां परमे व्योमन् यो वेद निहितं गुहायां परमे व्योमन् सोऽश्नुते सर्वान् कामान् सः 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 ब्रह्मणा विपश्चितेति ब्रह्मणा विपश्चितेति ब्रह्मणा विपश्चितेति तस्माद्वा एतस्मादात्मनः आत्मनः आकाशः सम्भूतः आकाशं भूतः आकाशं भूतः आकाशः सम्भूतः आकाशः सम्भूतः आकाशः सम्भूतः तस्माद्वा एतस्मादात्मन आकाशः सम्भूतः तस्मात्वा एतस्मात् आकाशः सम्भूतः तस्मात्वा एतस्मात् आत्मा आकाशः सम्भूतः गोपालकृष्ण जी आकाशाद्वायुः आकाशात् वायुः आकाशात् वायुः ओके गोपालकृष्ण जी सुन रहे नमस्ते जी वायोरग्निः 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 अग्नेरापः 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 अद्यः पृथिवी अद्य पृथिवी अद्य पृथिवी
पृथिव्या ओषधयः पृथिव्या ओषधयः पृथिव्या ओषधयः ओषधीभ्योऽन्नम् ओषधिभ्योऽन्न ओषधिभ्योऽन्नम् ओषधिभ्योऽन्नम् ओषधीभ्योऽन्नम् ओषधिभ्योऽन्नम् ओषधिभ्योऽन्नम् अन्नात् पुरुषः अन्नात् पुरुषः अन्नात् पुरुषः तवा एष पुरुषोऽन्नरसमयः स वा एष पुरुषोऽन्नरसमयः स वा एष पुरुषो अन्नरसमयः तस्येदमेव शिरः तस्येदमेव शिरः तस्येदमेव शिरः अयं दक्षिणः पक्षः अयं दक्षिणः पक्षः अयं दक्षिणः पक्षः अयमुत्तरः पक्षः अयम् उत्तरः पक्षः अयम् उत्तरः पक्षः अयमात्मा अयम् आत्मा अयम् आत्मा इदं पुच्छं प्रतिष्ठा इदं पृच्छं प्रतिष्ठा इदं पृच्छं प्रतिष्ठा तदप्येष श्लोको भवति ततत् एष श्लोको भवति ततत् एष श्लोको भवति गोविन्दराजजी अन्नाद्वै प्रजा प्रजायन्ते अन्नात् वै प्रजाः प्रजायन्ते अन्नात् वै प्रजाः प्रजायन्ते या काश्च पृथिवीगश्रुताः या काश्च पृथिवीगृसृताः या काश्च पृथिवीस्कृताः या काश्च पृथिवीगश्रुताः या काश्च पृथिवीगृसृताः या काश्च पृथिवीगृसृताः अतो अन्ने नैव जीवन्ति अतो अन्ने नैव जीवन्ति अतो अन्ने नैव जीवन्ति अतैन तपियन्त्यन्ततः अतैन तपियन्त्यन्ततः अतैन तपियन्त्यन्ततः अन्नगुं हि भूतानां ज्येष्ठम् अन्नगुं हि भूतानां ज्येष्ठम् अन्नगुं हि भूतानां ज्येष्ठम् तस्मात् सर्वौषधमुच्यते तस्मात् सर्वौषधमुच्यते तस्मात् सर्वौषधमुच्यते सर्वं वै तेन्नमाप्नुवन्ति सर्वं वै तेनमाप्नुवन्ति सर्वं वै तेनमाप्नुवन्ति येन्नं ब्रह्मोपासते येन्नं ब्रह्मोपासते येन्नं ब्रह्मोपासते अन्नगुं हि भूतानां ज्येष्ठम् अन्नगुं हि भूतानां ज्येष्ठम्
अन्नगुं हि भूतानां ज्येष्ठम् तस्मात् सर्वौषधमुच्यते तस्मात् शर्वौषधमुच्यते तस्मात् शर्वौषधमुच्यते अन्नात् भूतानि जायन्ते अन्नात् भूतानि जायन्ते अन्नात् भूतानि जायन्ते जातान्यन्नेन वर्धन्ते जातान्यन्नेन वर्तन्ते जातान्यन्नेन वर्तन्ते अध्यतेति च भूतानि अत्यदेति च भूतानि अत्यदेति च भूतानि तस्मादन्नं तदुच्यत इति तस्मात्तन्नं तशुच्यत इति तस्मात्तन्नं ततुच्यत इति तदुच्यत इति ततुच्यत इति ततुच्यत इति तस्मादन्नं तदुच्यत इति तस्मात्तन्नं ततुच्यत इति तस्मात्तन्नं ततुच्यत इति बोलो पंजी तस्माद्धा ये तस्मादन्न रसमयात् बोलो पंजी पिंगला कलाराजन जी सुनो तस्माद्वा ये तस्मादन्न रसमयात् तस्माद्वाये तस्मादन्नरसमयात् तस्माद्वाये तस्मादन्नरसमयात् अन्योन्तर आत्मा प्राणमयः अन्योन्तर आत्मा अप्राणमयः अन्योन्तर आत्मा अप्राणमयः तेनैष पूर्णः तेनैष पूर्णः तेनैष पूर्णः स वा एष पुरुषविद एव स वा एष पुरुषविद एव स वा एष पुरुषविद एव तस्य पुरुषविदता तस्य पुरुषविदताम् तस्य पुरुषविदताम् अन्वयं पुरुषविदः अन्वयं पुरुषविदः अन्वयं पुरुषविदः तस्य प्राणये वशिरः तस्य प्राणये वशिरः तस्य प्राणये वशिरः व्यानो दक्षिणः पक्षः व्यानो दक्षिणः पक्षः व्यानो दक्षिणः पक्षः अपान उत्तरः पक्षः अपान उत्तरः पक्षः अपान उत्तरः पक्षः आकाश आत्मा आकाश आत्मा आकाश आत्मा पृथिवी पुच्छं प्रतिष्ठा पृथ्वी पुच्छं प्रतिष्ठा पृथ्वी पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति तदप्येष श्लोको भवति
तदप्येष श्लोको भवति। लक्ष्मी सभापति जी। प्राणं देवा अनुप्राणन्ति प्राणं देवा अनुप्राणन्ति प्राणं देवा अनुप्राणन्ति मनुष्या पशवश्च ये मनुष्याः प्रशवश्च ये मनुष्याः पशवश्च ये प्राणो हि भूतानामायुः प्राणो हि भूतानामायुः प्राणो हि भूतानामायुः तस्मात् सर्वा युषमुच्यते युषमुच्यते तस्मात् सर्वा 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 युषमुच्यते सर्वमेव सर्वमेव आयुर्यन्ति सर्वमेव आयुर्यन्ति सर्वमेव आयुर्यन्ति ये प्राणं ब्रह्मोपासते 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 प्राणो हि भूतानामायुः प्राणो हि भूतानामायुः प्राणो हि भूतानामायुः तस्मात् सर्वायुषमुच्यत इति तस्मात् सर्वायुषमुच्यत इति तस्मात् सर्वायुषमुच्यत इति तस्यैष एव शारीर आत्मा तस्यैष एव शारीर आत्मा तस्यैष एव शारीर आत्मा यः पूर्वस्य यः पूर्वस्य तस्माद्वा एतस्मात् प्राणमयात् तस्माद्वा एतस्मात् प्राणमयात् तस्माद्वा एतस्मात् प्राणमयात् लक्ष्मी यस श्रीविद्याजी ஹரி ஓம் ஜி. தஸ்மாத் சர்வாயுஷம் உச்சியத்தையில வந்து மாக்கு மேல 2 கோடு போட்டுருக்கு. தஸ்மாத் இல்ல ஃபிளாட் and 2 இதுவும் இல்ல டபுள் இன்டென்ஷன். ஓகே 2 டாஷ் எடுத்துறணுமா? எடுத்துருங்க. अन्योन्तர ஆத்மா மனோமயः
अन्योन्तर Lakshmi is call for you. சொல்லுங்க சொல்லுங்க. अन्योन्तरात्मा मनोमयः अन्योन्तरात्मा मनोमयः तेनैष पूर्णः तेनैष पूर्णः तेनैष पूर्णः तवायेष पुरुषविद एव तव एष पुरुषभित एव तव एष पुरुषभित एव तवायेष पुरुषविद एव तव एष पुरुषभित एव तव एष पुरुषभित एव तस्य पुरुषविदथाम् तस्य पुरुषविधताम् तस्य पुरुषविधताम् तस्य पुरुषविदताम् तस्य पुरुषविधताम् तस्य पुरुषविधताम् अन्वयं पुरुषविदः अन्वयं पुरुषविदः अन्वयं पुरुषविदः तस्य यजुरेव शिरः तस्य यजुरेव शिरः तस्य यजुरेव शिरः ऋग्दक्षिणः पक्षः ऋग्दक्षिणः पक्षः ऋग्दक्षिणः पक्षः सामोत्तरः पक्षः सामोत्तरपक्षः सामोत्तरपक्षः आदेश आत्मा आदेश आत्मा आदेश आत्मा अथर्वाङ्गिरसः पुच्छं प्रतिष्ठा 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 तदप्येष श्लोको भवति तदप्येष श्लोको भवति तदप्येष श्लोको भवति मणिसुंदर जी मणिसुंदर जी Yes, yes. यतो वाचो निवर्तन्ते यचो वा निवर्तन्ते यतो वा निच निवर्तन्ते यतो वाचो निवर्तन्ते यतो वाचो निवर्तन्ते यतो वाचो निवर्तन्ते अप्राप्य मनसा सह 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 आनन्दं ब्रह्मणो विद्वान् आनन्दं ब्रह्मणो विद्वान् आनन्दं ब्रह्मणो विद्वान् न बिभेति कदाचनेति न बिभेति कदाचनेति न बिभेति कदाचनेति तस्यैष
एव शारीर आत्मा तस्यैष एव शारीर आत्मा तस्यैष एव शारीर आत्मा यः पूर्वस्य यः पूर्वस्य तस्माद्वा एतस्मान्मनोमयात् तस्माद्वा एतस्मान्मनोमयात् तस्माद्वा एतस्मान्मनोमयात् अन्योन्तर आत्मा विज्ञानमयः अन्योन्तर आत्मा विज्ञानमयः अन्योन्तर आत्मा विज्ञानमयः तेनैष पूर्णः तेनैष पूर्णः रामगिरिजी स वा एष पुरुषविद एव स वा एष पुरुषविद एव நீங்க பேசுறது கேட்கல கேக்குதாஜி கேட்கல சவாயேஷ புருஷவித ஏவ சவாயேஷ புருஷவித ஏவ तस्य पुरुषविधताम् तस्य पुरुषविदताम् तस्य पुरुषविदताम् अन्वयं पुरुषविदः अन्वयं पुरुषविदः अन्वयं पुरुषविदः तस्य श्रद्धैव शिरः तस्य श्रद्धैव शिरः तस्य श्रद्धैव शिरः ऋतं दक्षिणः पक्षः हृदं दक्षिणपक्षः हृदं दक्षिणपक्षः सत्यमुत्तरः पक्षः सत्यमुत्तरपक्षः सत्यमुत्तरपक्षः योग आत्मा योग आत्मा योग आत्मा महापुच्छं प्रतिष्ठा माहं पृच्छं प्रतिष्ठा माहं पृच्छं प्रतिष्ठा महापुच्छं प्रतिष्ठा महापुच्छं प्रतिष्ठा महापुच्छं प्रतिष्ठा तदप्येष श्लोको भवति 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 पंकजा महाराज विज्ञानं यज्ञं तनुते विज्ञानं यज्ञं तनुते विज्ञानं यज्ञं तनुते कर्माणि तनुतेऽपि च कर्माणि तनुतेऽपि च कर्माणि तनुतेऽपि च विज्ञानं देवा सर्वे विज्ञानं देवाः सर्वे विज्ञानं देवाः सर्वे ब्रह्मज्येष्ठमुपासते
ब्रह्मज्येष्ठमुपासते ब्रह्मज्येष्ठमुपासते विज्ञानं ब्रह्म चेद्वेद विज्ञानं ब्रह्म चेद्वैद विज्ञानं ब्रह्म चेद्वेद विज्ञानं ब्रह्म चेद्वेद विज्ञानं ब्रह्म चेद्वेद विज्ञानं ब्रह्म चेद्वेद तस्माच्चेन्न प्रमाद्यते तस्माच्चेन्न प्रमाद्यति तस्माच्चेन्न प्रमाद्यति शरीरे पाप्मनो हित्वा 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 सर्वान् कामान् समश्नुत इति सर्वान् कामान् समश्नुत इति सर्वान् कामान् समश्नुत इति तस्यैष एव शारीर आत्मा तस्यैष एव शारीर आत्मा तस्यैष एव शारीर आत्मा यः पूर्वस्य यः पूर्वस्य यः पूर्वस्य तस्माद्वा ये तस्माद् विज्ञानमयात् तस्माद्वा एतस्माद्विज्ञानमयात् तस्माद्वा एतस्माद्विज्ञानमयात् तस्माद्वा ये तस्माद्विज्ञानमयात् तस्माद्वा एतस्माद्विज्ञानमयात् तस्माद्वा एतस्माद्विज्ञानमयात् पद्मावती जी रघुनाथ जी नाचे ஹரி ஓம் ஜி இந்த சர்வான் காமான் சமஷ்ணுத அந்த வேர்ட்ல காமானுக்கு அப்புறமாவும் சமாக்கு முன்னாடியும் தகாரத்தோட ஒரு ஹாஃப் இருக்கு அது என்ன இல்ல அது இல்ல எடுத்துருங்க சர்வான் காமான் சமஷ்ணுத இது ஓகே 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 थैंक यू अन्योन्तर आत्मानन्दमयः पद्मावती जी हरि ओम जी अन्योन्तर आत्मा आनन्दमयः अन्योन्तर आत्मानन्दमयः तेनैष पूर्णः तेनैष पूर्णः तेनैष पूर्णः तवा एष पुरुषविद एव सवा एष पुरुषविद एव सवा एष पुरुषविद एव तस्य पुरुषविदताम् तस्य पुरुषविदताम् तस्य पुरुषविदताम् अन्वयं पुरुषविदः अन्वयं पुरुषविदः अन्वयं पुरुषविदः तस्य प्रियमेव शिरः तस्य प्रियमेव शिरः तस्य प्रियमेव शिरः मोदो दक्षिणः पक्षः मोधो दक्षिणः पक्षः मोधो दक्षिणः पक्षः प्रमोद उत्तरः
पक्षः प्रमोद उत्तरः पक्षः प्रमोद उत्तरः पक्षः आनन्द आत्मा आनन्द आत्मा आनन्द आत्मा ब्रह्मपुच्छं प्रतिष्ठा ब्रह्मपुच्छं प्रतिष्ठा ब्रह्मपुच्छं प्रतिष्ठा तदप्येष श्लोको भवति तदप्येष श्लोको भवति तदप्येष श्लोको भवति कंटिन्यू नेक्स्ट क्लास ॐ हरि ओम जी। शान्ति शान्ति शान्तिः यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देवनारायण नमोऽस्तुते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि समक्षपुरुषोत्तम अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष महेश्वर हरिः ओं तत्सत् ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति शान्ति शान्तिः हरिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ ధన్యవాదాలు గురుజీ இனிய தமிழ் புத்தாண்டு நல்வாழ்த்துக்கள் பிரபாவ வருஷம் Thank you. புத்தாண்டு நல்வாழ்த்துக்கள் ஜி Thank you ஜி எல்லாருக்கும் புத்தாண்டு வாழ்த்துக்கள். எல்லாருக்கும் Thank you. புத்தாண்டு வாழ்த்துக்கள். Thank you. Thank you. ஹரி ஓம் ஜி.